ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां धर्मलक्षणस्य विचारः संवृत्तः आसीत्। तत्रापि धर्मलक्षणस्य ब्रह्मणि अतिव्याप्तिः भवति, तत्परिहारार्थं पुरुषकृतिव्याप्यत्वमित्यादिकं दत्वा अतिव्याप्तिर्वारिता। उत्तरकाले धर्माधर्मशब्दयोः शक्यतावच्छेदकं किम् इत्यपि विचारः कृतः अस्ति। इत्येवं धर्मलक्षणविचारः प्राक्कक्षायां कृतः आसीत्। सम्प्रति विधिवादः स्तूयते। ननु करणत्वबोधकशब्दाभावात् यजेतस्वर्गकामः इत्यादौ कथं यागगतश्रेयस्साधनत्वस्य वेदबोध्यत्वम्? कश्च वा विधिः यद्बोध्यत्वं श्रेयस्साधनत्वस्य इति चेत् इति तत्र शङ्काग्रन्थः अस्ति। शङ्काग्रन्थद्वारा अवतरणिका विधेः निरूपणार्थम् उपक्रमः क्रियते। अवतरणिका न उपक्रमः क्रियते। प्राक् वेदबोधितश्रेयस्साधनत्वं धर्मस्य लक्षणम् इत्युक्तं। तन्निरूपणकाले श्रेयस्साधनत्वं वेदेन बोध्यते एवं तत्र उक्तः अस्ति। वेदेन बोध्यते, साधनत्वं बोध्यते इति कथं वक्तुं शक्यते? यतोहि यजेतस्वर्गकामः इत्यत्र स्वर्गरूपश्रेयस्साधनत्वं यागस्य अस्ति, वेदेन बोधितमस्ति इति कृत्वा यागस्य धर्मत्वं वक्तव्यं। परन्तु तत्र यागे साधनत्वबोधार्थं पदमेव नास्ति। करणत्वबोधकशब्दः अस्ति चेत् साधनत्वबोधः वेदेन भवितुमर्हति। तथा अत्र करणत्वबोधकशब्दो नास्ति किल। कः करणत्वबोधकशब्दः इति चेत् तृतीया विभक्तिः। यथा दध्ना जुहोति, पयसा जुहोति इत्यादिषु स्थलेषु तृतीयया विभक्त्या दधिपय आदीनां होमाङ्गत्वम् अवधार्यते, होमसाधनत्वम् अवधार्यते, अथवा इष्टसाधनत्वं वेदेन अवधार्यते इति कृत्वा दधिपय आदीनां धर्मत्वं व्यवस्थापयितुं शक्यते चेदपि यागस्य साधनत्वं कथं निरूपितं भवति इत्येवम्। अतः करणत्वबोधकशब्दाभावात् तृतीया विभक्तिर्नास्ति इति कृत्वा यजेतस्वर्गकामः इत्यस्मिन् स्थले कथं तत्र निरूपणम् इत्येवं शङ्का। तत्र समन्वयः कथं, साधनत्वबोधः एव न भवति किल इति। इत्यादौ कथं यागगतश्रेयस्साधनत्वस्य वेदबोध्यत्वम्? अत्र श्रेयस्साधनत्वं वेदेन बोध्यते इति कथं निरूपणीयं? वेदबोध्यत्वं कथमत्र उपपादनीयं? पदं नास्ति किल इति शङ्का। कश्च वा विधिः यद्बोध्यत्वं श्रेयस्साधनत्वस्य? इदानीं तत्र विधिबोधितश्रेयस्साधनत्वमिति पूर्वं निरूपितमासीत्। तत्र ज्ञाने इतिव्याप्तिवारणार्थं वेदबोधितत्वं त्यक्त्वा विधिबोधितत्वं धर्मलक्षणे निवेश्यते इति पूर्वं तावत् तत्र निरूपितमासीत्। विहाय विधिबोधितत्वं देयं, वेदबोधितत्वं विहाय विधिबोधितत्वं देयमिति पूर्वं निरूपितं। तदादाय अत्र तल्लक्षणमादाय अत्र विचारः क्रियते। विधिर्नाम कः पदार्थः? किमर्थमयं विचारः कर्तव्यः इति चेत् लक्षणघटकीभूतस्य एकस्य पदार्थस्य स्पष्टत्वे समग्रं लक्षणम् अस्पष्टं भवति। घटितार्थबुद्धिं प्रति घटकार्थज्ञानं कारणं। विधिपदघटितलक्षणं यदि क्रियते, घटकीभूतस्य विधेः स्वरूपं यावता स्पष्टतया न ज्ञायते, धर्मलक्षणमपि तद् घटितं धर्मलक्षणमपि अस्पष्टमेव भवति। अतः तस्यापि निरूपणं कर्तव्यम् इति। अतः यद्बोध्यत्वं श्रेयस्साधनत्वस्य, तादृशः विधिः कः? विधिः श्रेयस्साधनत्वं बोधयति इत्युक्तं। तादृशः विधिः कीदृशः, तस्य स्वरूपं किम् इत्यादि विचारः कर्तव्यः।
अतः शङ्कामुखेन अत्र निरूपणम् आरब्धम् इति चेत् इत्येवं शङ्काग्रन्थः अस्ति। गते ग्रन्थे पूर्वमीमांसाशास्त्रप्रमेयस्य धर्मस्य वेदबोधितश्रेयस्साधनताकत्वं लक्षणं प्रदर्श्य वेदेन इष्टसाधनताबोधनप्रकारप्रतिपादनमुखेन बलवदनिष्ठ अननुबन्धित्वं कृतिसाध्यत्वम् इष्टसाधनत्वञ्च लिङ्गर्थः इति नैयायिकमतं दूषयितुं स्वमते तन्निर्धारयितुञ्च उपक्रमते ननु करणत्वेति। व्याख्याग्रन्थः गते ग्रन्थे पूर्वमीमांसाशास्त्रप्रमेयस्य धर्मस्य वेदबोधितश्रेयस्साधनताकत्वं लक्षणं प्रदर्श्य। गते ग्रन्थे नाम धर्मलक्षणविचारग्रन्थे पूर्वमीमांसाशास्त्रप्रमेयस्य प्रमेयीभूतः यः धर्मः तस्य लक्षणं प्रदर्शितमस्ति वेदबोधितश्रेयस्साधनताकत्वमिति लक्षणं प्रदर्शितमस्ति प्राग्ग्रन्थे। वेदेन इष्टसाधनताबोधनप्रकारप्रतिपादनमुखेन इदानीं किं क्रियते इति निरूप्यते। प्राग्ग्रन्थे तु तथा लक्षणं प्रदर्शितम्। इदानीं किं क्रियते? वेदेन इष्टसाधनताबोधनप्रकारप्रतिपादनमुखेन वेदः कथम् इष्टसाधनतां बोधयति, तत्र कः मार्गः कथं बोधयति इति कः प्रकारः तत्र इष्टसाधनत्वाक्षेपे इत्येवं प्रतिपादनमुखेन तत्प्रतिपादनद्वारा बलवदनिष्ठ अननुबन्धित्वं कृतिसाध्यत्वम् इष्टसाधनत्वञ्च लिङ्गर्थः इति नैयायिकानां यद् मतम् इत्येतत् त्रितयं लिङ्गर्थः इति नैयायिकानां यद् मतमस्ति तादृशं मतं दूषयितुम् अस्य दूषणं कृत्वा स्वमते तन्निर्धारयितुञ्च उपक्रमते। एतेषाम् अन्यथा एव लाभः वर्तते। एतेषां बलवदनिष्ठ अननुबन्धित्व कृतिसाध्यत्व इष्टसाधनत्वानां प्रमाणान्तरेणैव लाभः वक्तुं शक्यते। अतः अनन्यलभ्यशब्दार्थः इत्यादि न्यायेन एतेषां शब्दार्थत्वं न ग्राह्यम् अन्यलभ्यत्वात् इत्येवं रीत्या स्वमते तस्य निर्धारणं कर्तव्यम्। अतः उपक्रमते ननु करणत्वेति। करणत्वबोधकशब्दः तृतीया विभक्तिः कर्तृकरणयोस्तृतीया इत्यनुशासनबलात्। न हि यजेत इत्यत्र यागगतसाधनत्वबोधकस्तादृशः शब्दोऽस्ति। ज्योतिष्टोमेन इत्यत्र तृतीया तु यागीयकरणत्वं बोधयितुं नेष्टे इति भावः। तत्र करणत्वबोधकशब्दाभावात् इत्यस्य व्याख्यानं। करणत्वबोधकशब्दः नास्ति इत्यत्र निरूपितं। करणत्वबोधकशब्दः कः इति जिज्ञासायमुच्यते। तृतीया विभक्ति। तृतीयायाः विभक्तेः करणत्वबोधकत्वं कथं ज्ञातम् इति जिज्ञासायामुक्तं कर्तृकरणयोस्तृतीया इत्यनुशासनबलात्। पाणिनीय अष्टाध्यायीसूत्रमस्ति कर्तृकरणयोस्तृतीया। तृतीया विभक्तेः कर्ता करणञ्च अर्थः इत्येवं ज्ञायते। कर्तृत्वं करणत्वञ्च तृतीया विभक्तेरर्थः इत्यनुशासनवशादस्माभिः स्वीक्रियते। तस्मात् करणत्वबोधकशब्दः तृतीया विभक्तिः पाणिन्यनुशासनवशात् स्वीक्रियते इति। प्रकृते च तादृशः शब्दो नास्ति। न हि यजेत इत्यत्र यागगतसाधनत्वबोधकः तादृशः शब्दः अस्ति। यजेत इत्यस्मिन् स्थले यागस्य इष्टसाधनत्वं वेदेन बोधितमस्ति इति वक्तव्यं। साधनत्वञ्च करणत्वरूपं। तद्बोधकशब्दः तृतीया विभक्तिः। सा च तृतीया विभक्तिः यजेत इत्यत्र नास्ति। अतः तादृशः शब्दः न हि अस्ति। ननु ज्योतिष्टोमेन इत्यत्र तृतीया विभक्तिरस्ति। ज्योतिष्टोमो नाम कः? यागः एव। तर्हि ज्योतिष्टोमात्मके यागे ज्योतिष्टोमेन इति तृतीया विभक्त्या साधनत्वं बोधितमेव अस्ति किल। अतः यागस्य साधनत्वं तृतीयया विभक्त्या ज्योतिष्टोमेन इत्यत्र तृतीयया विभक्त्या साधनत्वं बोधयितुं शक्यते किल इति चेत् तत्र उच्यते ज्योतिष्टोमेन इत्यत्र तृतीया तु यागीयकरणत्वं बोधयितुं नेष्टे। यागकरणत्वं बोधयितुम् अस्यास्तृतीया सामर्थ्यं नास्ति। किमर्थम् इति चेत् ज्योतिष्टोमः यद्यपि यागः भवतु
तथापि ज्योतिष्टोमशब्दस्य अर्थः कः विशेषतः इति चेत् ज्योतींषि स्तोमाः यस्य इति बहुव्रीहिसमासः अस्ति। ज्योतींषि स्तोमाः यस्य इति बहुव्रीहिसमासेन ज्योतिष्टोमशब्दः निष्पन्नः अस्ति। बहुव्रीहिशब्दस्य अन्यपरार्थत्वेपि अन्यपदार्थः विशेष्यविधया तत्र विशेषतः न भासते। सामान्यतः ज्योतिस्तोमकः कश्चित् इत्येव तत्र बुध्यते, सः यागः एव इति ज्योतिष्टोमशब्दात् न प्रतीयते। समभिव्याहारेण प्रतीयतां नाम समभिव्याहारेण तस्य विशेषस्य निर्णयः भवतु नाम, तथापि ज्योतिष्टोमशब्देन यागः बुध्यते इति नास्ति। बहुव्रीहिः वर्तते इति कृत्वा अन्यपदार्थः सामान्यतः प्रतीयते, न तु विशेषतः तत्त्वेन। तस्मात् यागीयकरणत्वं बोधयितुं नेष्टे। ज्योतिष्टोमेन इत्यत्र यद्यपि तृतीया स्यात्, ज्योतिष्टोमः अन्ततो गत्वा यागः एव इति अर्थः पर्यवस्यति चेदपि अत्र यागस्य यागत्वेन बोधः ज्योतिष्टोमपदात् न भवति इति कृत्वा तदीयं यागनिष्ठं करणत्वं बोधयितुम् अस्याः तृतीयायाः सामर्थ्यं नास्ति इत्यर्थः। तस्मात् प्रश्नस्य अवकाशः अस्ति, कथं तत्र यागगतश्रेयस्साधनत्वस्य वेदबोध्यत्वम् इत्येवं। तदेतदाह कथं यागगते इति। तथा च वेदबोधितश्रेयस्साधनताकत्वमिति धर्मलक्षणम् अत्र अव्याप्तम् इति भावः। यागे साधनत्वबोधार्थं पदं नास्ति इति कृत्वा वेदबोधितश्रेयस्साधनत्वं नास्ति। तर्हि अत्र धर्मलक्षणस्य अव्याप्तिः। वस्तुतः यागस्य धर्मत्वम् इष्यते, तद् अत्र लक्षणं न समन्वयति इति कृत्वा अव्याप्तिः स्यात्। अव्याप्तिः इति किमर्थं निरूपितम्? असम्भवः इति किमर्थं नोच्यते इति चेत् दध्ना जुहोति पयसा जुहोति इत्यादिषु स्थलेषु लक्षणसमन्वयः भवत्येव। यतोहि तत्र तृतीया विभक्तिरस्ति। दधिनिष्ठं करणत्वं तदपि होमनिरूपितं, होमरूपं यदिष्टं तत् साधनत्वं वेदेन बोधितमस्ति इति कृत्वा तत्र समन्वयः वक्तुं शक्यते, यागे समन्वयः वक्तुं न शक्यते इत्यभिप्रायेण अत्र अव्याप्तिः इत्येवं निरूपितम्। विधिबोधितश्रेयस्साधनताकत्वमिति विधिपदघटितधर्मलक्षणाश्रयणेन आह कश्चात्र विधिः। अत्र पूर्वोक्तरीत्या विधिबोधितश्रेयस्साधनताकत्वं ज्ञाने अतिव्याप्तिवारणार्थं विधिपदघटितं लक्षणं पूर्वं निरूपितमासीत्। यद्यपि अग्रे गत्वा तस्य अपेक्षा नास्ति, तस्यापि धर्मत्वमिष्यते इत्याद्युक्तं, परन्तु तत्र अयमप्येकः पक्षः आसीत्। तस्मिन् पक्षे विधिपदघटितधर्मलक्षणम् आश्रित्य तादृशधर्मलक्षणाश्रयणेन तस्मिन् पक्षे विधिः तत्र घटकीभूतः अस्ति। अतः प्रश्नः क्रियते, कश्चात्र विधिः इत्येवं। स्वतः कश्च वा विधिः इति अस्ति, कश्चात्र विधिरिति पाठभेदः। विधिबोधकशब्दः कः इति प्रश्नस्य आशयः। तदभावे लक्षणस्य असम्भवः एव इति भावः। तदभावे नाम अत्र विधिपदघटितं लक्षणं घटितार्थः यदि स्पष्टतया न निरूपितः यदि च शशशृङ्गसदृशः स्यात्, तर्हि तत्र लक्षणम् असम्भावितमेव भवति। किमर्थं? घटकीभूतः पदार्थः यद्यप्रसिद्धः तर्हि घटितं लक्षणमप्यप्रसिद्धमेव भवति। तर्हि क्वचिदपि तस्य समन्वयः वक्तुं न शक्यते अप्रसिद्धत्वादेव। अतः लक्षणस्य असम्भवः एव तत्र स्यात्। अतः घटकीभूताः सर्वेपि पदार्थाः तत्त्वेन निरूपणीयाः इत्यभिप्रायः अस्ति। इत्येवं रूपेण शङ्कामुखेन अत्र आरम्भः कृतः। तदुत्तरकाले नैयायिकानां मतस्य अत्र निरूपणं क्रियते, लिङ्गर्थे तार्किकाणाम् अभिप्रायः इत्येवम्। अत्र तार्किकाः लिङ्गादिश्रवणोत्तरं प्रवृत्तिदर्शनात् प्रवृत्तिसामग्रीजननद्वारा लिङ्गादिज्ञानस्य प्रवृत्तौ उपयोगः इति तावदविवादः। लिङ्गादिश्रवणोत्तरं आदिशब्देन लोट् प्रत्ययः सव्यप्रत्ययः इत्यपि स्वीकर्तुं शक्यते। यथा यजेत स्वर्गकामः भवतु, अथवा अहरः सन्ध्यामुपासीत इति लिङ्गादिश्रवणोत्तरं भवतु। तदुत्तरकाले प्रवृत्तिर्दृश्यते।
यथा गुरुः गामानय इति वदति चेदपि तत्र शिष्याणां प्रवृत्तिर्दृश्यते। स्वाध्यायः अध्येतव्यः इति तव्यप्रत्ययस्यापि एवं ग्रहणं कर्तुं शक्यते। अतः गामानय इति लिङ्गादिश्रवणोत्तरं शिष्याणां प्रवृत्तिर्दृष्टा अस्ति। अतः लिङ्शब्दश्रवणस्य तज्ज्ञानस्य प्रवृत्तौ उपयोगः वक्तव्यः। यतोहि तादृशलिङ्शब्दश्रवणमस्ति चेत् प्रवृत्तिर्भवति, अन्यथा न भवति इत्येवम्। अतः प्रवृत्तिदर्शनात् प्रवृत्तिसामग्रीजननद्वारा लिङ्गादिज्ञानस्य प्रवृत्तौ उपयोगः इति तावदभिवादम्। लिङ्शब्दज्ञानेन साक्षात् प्रवृत्तिर्भवति इति तु नास्ति, मध्ये अन्यकारणान्यपि वर्तन्ते। अतः उक्तं प्रवृत्तिसामग्रीजननद्वारा। प्रवृत्त्याः काचन सामग्री अस्ति, कारणं किञ्चिदस्ति, तादृशकारणस्य उत्पत्तिद्वारा लिङ्गादिज्ञानस्य प्रवृत्तोपयोगः। साक्षात् लिङ्गादिज्ञानं जातं प्रवृत्तिर्भवति अग्रिमक्षणे इत्यादि नास्ति, मध्ये अन्यदपि कारणसम्पादनं, प्रवृत्तिकारणसम्पादनं लिङ्गादिज्ञानेन क्रियते इति तु तावदभिवादम्। इदं सर्वमतसिद्धमस्ति, केवलं नैयायिकैरेव स्वीक्रियते इति नास्ति, मीमांसकानामपि तथा इष्यते एव। अतः अविवादमिति शब्दः अत्र प्रयुक्तः अस्ति। तर्हि प्रवृत्तिसामग्रीजननद्वारा लिङ्गादिज्ञानस्य तत्र उपयोगः उक्तः। प्रवृत्तिसामग्री का इति जिज्ञासा भविष्यति, अतः उक्तं तत्सामग्री च कृतिसाध्यत्वप्रकारक इच्छारूपा चिकीर्षा। प्रवृत्तिसामग्री कृतिसाध्यत्वप्रकारक इच्छारूपा चिकीर्षा। इच्छा, कीदृशी इच्छा? इदं मत् कृतिसाध्यं भवतु, मत्तः इदं साधितं भवतु, मत्कृत्य मत्प्रयत्नेन इदं सिद्धं भवतु इत्येवं रूपेण या इच्छा अस्ति सा चिकीर्षा इत्युच्यते। तदेव तस्याः चिकीर्षायाः लक्षणमपि तत्र उक्तं। कृतिसाध्यत्वप्रकारिक इच्छा, मत्कृतिसाध्यं भवतु, मत्तः इदं साधितं भवतु इत्येवं रूपेण या इच्छा, तस्याः इच्छायाः प्रकारः कः इति चेत् कृतिसाध्यत्वम्। अतः उक्तं कृतिसाध्यत्वप्रकारक इच्छा चिकीर्षा। सा चिकीर्षा अस्ति चेत् प्रवृत्तिः भवति। अतः चिकीर्षा प्रवृत्तिसामग्री का इति चेत् चिकीर्षा एव। तर्हि लिङ्गादिश्रवणस्य प्रवृत्तिसामग्रीजननद्वारा नाम चिकीर्षाजननद्वारा उपयोगः वा इति चेन्न। किमर्थं? तस्याश्च स्वरूपसत्याः कारणत्वात् तत्र लिङ्गादिज्ञानस्य अनुपयोगेऽपि। तस्याश्च चिकीर्षा कथं कारणम् इति चेत् स्वरूपसत्कारणं, विद्यमानं सत्कारणं। नाम चिकीर्षा आत्मन्यस्ति चेदलं प्रवृत्तिर्भवति। चिकीर्षा ज्ञातव्या इति निर्बन्धः नास्ति, मम एवम् इच्छा अस्ति इति ज्ञातव्यमिति निर्बन्धः नास्ति। इच्छा अस्ति चेत् प्रवृत्तिर्भवति। इदमेव स्वरूपसत्याः कारणत्वादित्यनेन उक्तं। स्वरूपसत्कारणमित्यस्य विद्यमानं सत्कारणमित्यर्थः। अतः तस्याः ज्ञानमपेक्षते इति निर्बन्धो नास्ति। इदं किमर्थं तथा उच्यते इति चेत् लिङ्गादिज्ञानमस्ति चेत् तत् पदज्ञानं पदार्थ उपस्थितिं जनयति। तर्हि पदार्थोपस्थितिर्नाम ज्ञायमानं किञ्चित् अस्ति तत्र, परन्तु चिकीर्षा तु विद्यमानं सत्कारणं ज्ञायमानं सत्कारणमिति नास्ति। अतः चिकीर्षायां चिकीर्षायां लिङ्गादिशब्दस्य शक्तिरस्ति इति वक्तुं न शक्यते। यतोहि चिकीर्षाज्ञानं पदार्थोपस्थितिः चिकीर्षाज्ञानम् इत्यादि वक्तुं न शक्यते, स्वरूपसत्कारणमस्ति इति। अतः तत्र लिङ्गादिज्ञानस्य उपयोगः वक्तुं न शक्यते चेदपि चिकीर्षा कारणीभूतज्ञाने तदुपयोगः कल्प्यते। चिकीर्षायाः कारणीभूतं किञ्चित् ज्ञानम्, इच्छायाः कारणीभूतं ज्ञानं भवति, इच्छाकारणं ज्ञानं भवति। तादृशज्ञाने तदुपयोगः कल्प्यते, लिङ्गादिज्ञानस्य उपयोगः कल्प्यते इति। नाम लिङ्गादिज्ञानेन किञ्चित् अन्यज्ञानं भवति, तज्ज्ञानादनन्तरं चिकीर्षा भवति, चिकीर्षायाः अनन्तरं प्रवृत्तिर्जायते इत्येवमर्थः तत्र उक्तः भवति। तर्हि लिङ्गादिपदज्ञानादनन्तरं चिकीर्षाकारणीभूतं ज्ञानं पदार्थोपस्थितिरूपं भवति इत्युक्तमस्ति। तर्हि तत्र चिकीर्षाकारणीभूतज्ञाने विषयः कः इत्येवं जिज्ञासा भवति। अतः उक्तं तच्च बलवदनिष्ठ अननुबन्धित्वज्ञानं
कृतिसाध्यत्वज्ञानम् इष्टसाधनत्वज्ञानञ्च। चिकीर्षाजनकज्ञानं त्रितयमस्ति, बलवदनिष्ठ अननुबन्धित्वज्ञानमपि कृतिसाध्यत्वज्ञानमपि इष्टसाधनत्वज्ञानम् इत्येतत् ज्ञानत्रयमस्ति चेत् चिकीर्षा भवति। वस्तुतः नैयायिकैः त्रितयविषयकम् एकं ज्ञानं स्वीक्रियते, बलवदनिष्ठ अननुबन्धित्व कृतिसाध्यत्व इष्टसाधनत्वविषयकम् एकं ज्ञानमिति। अत्र ज्ञानत्रयमुक्तं, यथा कथञ्चिदपि अत्र निरूपयितुं शक्यते। अयमपि एकः पक्षः स्यात् इत्येवं बलवदनिष्ठाननुबन्धित्वज्ञानं कृतिसाध्यत्वज्ञानम् इष्टसाधनत्वज्ञानञ्च चिकीर्षां प्रति कारणीभूतज्ञानानि वर्तन्ते। अतः एतेषु त्रिषु लिङ्गादिज्ञानस्य उपयोगः कल्पयितुं शक्यते। अन्यतमाभावे एतेषां त्रयाणां का अपेक्षा, एकं किञ्चित् निरूप्यताम्। त्रयाणां निरूपणं किमर्थं क्रियते इति जिज्ञासायां त्रयाणामप्यत्यन्तम् अपेक्षा अस्ति इति अत्र निरूप्यते। अन्यतमाभावे इत्यनेन तथा निरूप्यते, नाम अन्वयव्यतिरेकाभ्यां कार्यकारणभावः सिद्ध्यति। एतत्सत्त्वे एतत्सत्त्वं, कारणसत्त्वे कार्यसत्त्वं, कारणाभावे कार्याभावः इत्येवम्। बलवदनिष्ठ अननुबन्धित्वादिज्ञानमस्ति चेत् प्रवृत्तिर्भवति इत्यंशः। इत्येतेषां त्रयाणां मध्ये एकः कश्चन नास्ति चेत् प्रवृत्तिर्न भवति इत्यंशः यदि निरूप्यते, तर्हि एतेषाम् अत्यन्तम् आवश्यकत्वम् अस्ति इति द्योतितं भवति, कारणत्वञ्च सिद्ध्यति। अतः व्यतिरेकप्रदर्शनद्वारा कारणत्वं व्यवस्थाप्यते अन्यतमाभावे इत्यनेन। अन्यतमाभावे इतरद्वयसत्त्वेऽपि मधुविषसम्पृक्तान्नभोजने चन्द्रस्पर्शे मण्डलीकरणादौ च प्रवृत्त्यदर्शनात् अन्यतमं किञ्चिन्नास्ति। त्रिषु बलवदनिष्ठाननुबन्धित्वादि त्रिषु अन्यतमं किञ्चिन्नास्ति चेत् इतरद्वयसत्त्वेऽपि अन्यत् द्वयमस्ति, एकं किञ्चिन्नास्ति इत्यवस्थायामपि प्रवृत्तिर्न दृश्यते इत्यनेन व्यतिरेकः प्रदर्शितो भवति, तेन कारणत्वं दृढीकृतं भवति। तद् कथम् इत्येवम् अत्र उच्यते। मधुविषसम्पृक्तान्न भोजने प्रथमतः बलवदनिष्ठ अननुबन्धित्वस्य कारणत्वव्यवस्थापनं, तस्य सार्थक्यनिरूपणम्। अत्र बलवदनिष्ठ अननुबन्धित्वं नास्ति। अत्र नाम मधुविषसम्पृक्तान्न भोजने बलवदनिष्ठ अननुबन्धित्वं नास्ति, कृतिसाध्यत्वम् इष्टसाधनत्वञ्च वर्तते। मधुविषसम्पृक्तान्न भोजनं कृत्या साधयितुं शक्यते, भोजनं कृत्या साधयितुं शक्यते चेत् मधुविषसम्पृक्तान्न भोजनमपि कृत्या साधयितुं शक्यते। तत्र इष्टसाधनत्वमप्यस्ति। कथं? मधुना विषेण च सम्पृक्तं नाम संयुक्तम् अन्नम्। भोजनमित्यत्र अन्ने किं किं मिश्रितमस्ति इति चेत् मधुना सह अपि मिश्रणमस्ति, विषेण सह अपि मिश्रणमस्ति, अन्नस्य मिश्रणमस्ति इति द्वयमप्यस्ति। तत्र मधु वर्तते इति कृत्वा मधुररस आस्वादः भवति इति कृत्वा इष्टसाधनत्वं मधुविषसम्पृक्तान्नभोजने अस्ति। इष्टं मधुररस आस्वादः भोगः, तत् साधनत्वम् अस्य मधुसम्पृक्त अन्नभोजनस्य अस्ति इति कृत्वा इष्टसाधनत्वं वर्तते। कृतिसाध्यत्वञ्च पूर्वोक्तरीत्या अस्त्येव, परन्तु बलवदनिष्ठ अननुबन्धित्वं नास्ति। किमर्थं? विषेणापि सम्पृक्तमिदमन्नमस्ति, विषसम्पर्कावशादेव तत्र भोजने कृते मरणं भविष्यति इति स्थितिः। अतः बलवद्यदनिष्टं मरणम्, अत्यन्तमनिष्टं मरणं, तादृशमरण अनुबन्धित्वं नाम जनकत्वमेव अस्मिन् भोजने अस्ति, बलवदनिष्ठ अनुबन्धित्वमेव अस्मिन् भोजने अस्ति, अननुबन्धित्वं नास्ति इति कृत्वा प्रथमं तत्र न वर्तते, बलवदनिष्ठ अननुबन्धित्वं नास्ति इति कृत्वा मधुविषसम्पृक्तान्नभोजने कस्यापि प्रवृत्तिर्न भवति इत्येवं। ये मरणोन्मुखाः तेषां प्रवृत्तिर्भवतु नाम, परन्तु सामान्यतः अत्र उच्यते तेषां दृष्ट्या तु तत्र बलवदनिष्ठ अननुबन्धित्वमप्यस्त्येव। अस्तु, सः अन्यः विषयः। सामान्यतः मधुविषसम्पृक्तान्नभोजने बलवदनिष्ठ अननुबन्धित्वं नास्ति इति कृत्वा प्रवृत्तिर्न भवति। तस्मात् बलवदनिष्ठ अननुबन्धित्वमपि प्रवृत्तिं प्रति
उपयोगी अस्ति तज्ज्ञानमपि प्रवृत्तिं प्रत्यपेक्षते इत्यंशः द्योतितो भवति। द्वितीयं कृतिसाध्यत्वस्य सार्थक्यमुच्यते। चन्द्रस्पर्शे कृतिसाध्यत्वं नास्ति। चन्द्रस्पर्शः नाम चन्द्रमण्डलस्य स्पर्शः सः बलवदनिष्ठ अननुबन्धी अस्ति। बलवद् अनिष्टं मरणादिकं तन्न जनयति। चन्द्रस्य स्पर्शे कृते मरणं भवति इत्यादि नास्ति। विद्युतः स्पर्शे कृते मरणं भवति, तद्वदत्र चन्द्रस्य स्पर्शे कृते मरणं भवति इत्यादि किञ्चित् नास्ति इति बलवदनिष्ठ अननुबन्धित्वम् अस्ति। इष्टसाधनत्वमप्यस्ति। तत्र बालकानाम् अत्यन्तम् इष्टं चन्द्रं दृष्ट्वैव भोजनं कुर्वन्ति बालकाः काचित्। अतः चन्द्रस्पर्शे बालकानाम् इष्टसाधनत्वमस्ति। अन्येषामपि तत्र इष्टसाधनत्वं स्वैरिणां भवितुमर्हति। तादृशचन्द्रस्पर्शस्य इष्टसाधनत्वमपि अस्ति, परन्तु तत्र कृतिसाध्यत्वं नास्ति। किमर्थम्? चन्द्रपर्यन्तं गन्तुम् अस्माभिर्न शक्यते। अस्मत्कृत्य तावत्पर्यन्तं गन्तुं न शक्यते। गमनमेव यदि न भवति तर्हि स्पर्शोऽपि न भवति। अतः तादृशस्पर्शः, चन्द्रस्य स्पर्शः यः वर्तते तत् अस्मत्कृत्या साधयितुं न शक्यते इति वस्तुतः अस्ति। अतः कृतिसाध्यत्वं चन्द्रस्पर्शे नास्ति। तर्हि कृतिसाध्यत्वं नास्ति चेत् कृतिसाध्यत्वज्ञानमपि न भवति। कृतिसाध्यत्वज्ञानं नास्ति इति अन्यद्वयमप्यस्ति। इष्टसाधनत्वमप्यस्ति, बलवदनिष्ठ अननुबन्धित्वमप्यस्ति इति कृत्वा तज्ज्ञानम् उपपादयितुं शक्यते, परन्तु कृतिसाध्यत्वज्ञानं न सम्भवति इति। तस्मात् तत्र प्रवृत्तिः न भवति। चन्द्रस्पर्शे प्रवृत्तिर्वक्तुं न शक्यते। एकं किञ्चित् नास्ति इति कृतिसाध्यत्वस्य अत्र सार्थक्यं निरूपितं भवति। तदुत्तरकाले मण्डलीकरणादौ च प्रवृत्तिदर्शनादिति। मण्डलीकरणमिति बौद्धानां कश्चन आचारविशेषः इति व्याख्याने उच्यते। बौद्धानां तत्र कश्चन आचारविशेषः, तत्र बलवदनिष्ठ अननुबन्धित्वमस्ति। मण्डलीकरणं क्रियते चेत् कश्चन आचारविशेषः, हिंसादिकं तत्र किमपि नास्ति। अतः बलवदनिष्ठं किमपि तत्र न भवति, न निषिद्धं तत्। अतः बलवदनिष्ठं मरणादिकं वा प्रत्यवायो वा अधर्मोत्पत्तिर्वा तत्र न भवति इति बलवदनिष्ठ अननुबन्धित्वमस्ति। कृत्या साधयितुं शक्यते, मनुष्येण अस्माभिश्च कृत्या साधयितुं शक्यते इति कृतिसाध्यत्वमप्यस्ति। तथापि इष्टसाधनत्वं नास्ति वैदिकानां शिष्टानाम्। किमर्थम् इति चेत् मण्डलीकरणं क्रियते चेत् अस्माकम् इष्टं किञ्चित् लभ्यते इति तु नास्ति। तेषां तत्र भवतु नाम बौद्धानाम् आचारविशेषः अस्ति, ते तथा कुर्वन्ति चेत् तेषां किञ्चित् इष्टं सिद्ध्यति, तथा भवतु। परन्तु वैदिकानां शिष्टानाम् इष्टं तत्र न सिद्ध्यति। अतः वैदिकानां तत्र इष्टसाधनत्वं नास्ति इति कृत्वा वैदिकानां तत्र प्रवृत्तिर्न भवति। इष्टसाधनत्वज्ञानं वैदिकानां तत्र नास्ति इत्येवं रीत्या। अतः इष्टसाधनत्वस्य अभावे, तज्ज्ञानस्य अभावे प्रवृत्तिर्न दृश्यते इति व्यतिरेकेण इष्टसाधनत्वज्ञानं प्रवृत्तिं प्रत्यत्यन्तम् आवश्यकम् इत्यंशः अत्र द्योतितः। आहत्य स्थलत्रयमादाय बलवदनिष्ठ अननुबन्धित्वज्ञानस्य, कृतिसाध्यत्वज्ञानस्य, इष्टसाधनत्वज्ञानस्य च अत्यन्तम् अपेक्षा अस्ति। एकं नास्ति चेदपि प्रवृत्तिर्न भवति इत्यंशः अत्र द्योतितः। तेषां कारणत्वं दृढीकृतमस्ति। अतः लिङ्गादिज्ञानेन त्रितयज्ञानजननात् लिङ्गादेर्बलवदनिष्ठ अननुबन्धित्वे, कृतिसाध्यत्वे, इष्टसाधनत्वे च शक्तिः। लिङ्गादिज्ञानेन, लिङ्लोट्तव्यदित्यादिज्ञानेन त्रितयज्ञानजननात्, बलवदनिष्ठ अननुबन्धित्वादि यत् त्रितयं पूर्वमुक्तं तद्विषयकज्ञानं जायते इत्येवम्। अतः लिङ्गादिशब्देन तादृशज्ञानं भवति इति कृत्वा लिङ्गादिशब्दस्य तेषु त्रिषु शक्तिः अङ्गीकर्तव्या इत्येवम् अर्थः। अतः लिङ्गादेः बलवदनिष्ठ अननुबन्धित्वे, कृतिसाध्यत्वे, इष्टसाधनत्वे च शक्तिः स्वीक्रियते। तेन किं भविष्यति? लिङ्गादिज्ञानेन शक्तिग्रहद्वारा, शक्तिस्मृतिद्वारा इत्येतेषां त्रयाणामपि उपस्थितिर्भवति, पदार्थोपस्थितिर्भवति। बलवदनिष्ठ अननुबन्धित्वादि त्रयाणामपि पदार्थोपस्थितिः भवति। त्रयाणामपि पदार्थानाम् उपस्थितिर्भवति शक्तिग्रहद्वारा, शक्तिस्मृतिद्वारा। त्रयाणां
अनुपस्थितिरस्ति चेत् अग्रे चिकीर्षा भवति, चिकीर्षाद्वारा प्रवृत्तिर्भवति इति लिङ्गादि शब्दस्य प्रवृत्त उपयोगः परम्परया उक्तः भवति इत्येवम्। अतः त्रिषु शक्तिः स्वीक्रियते। तत्रापि विशेषणविशेष्यभावे विनिगमनाविरहात् प्रत्येकं शक्तिः। तत्र अर्थत्रयमुक्तं, बलवदनिष्ठ अननुबन्धित्वादि अर्थत्रयमुक्तं। त्रिषु अर्थेषु भिन्ना भिन्ना शक्तिर्वा अथवा त्रिषु एका शक्तिर्वा इति चेत् त्रिषु एका शक्तिरेव स्वीक्रियते इति अत्र उक्तं। भिन्ना भिन्ना शक्तिः स्वीक्रियते चेत् गौरवमस्ति इति कदाचित् शङ्का स्यात्। एका शक्तिः स्वीक्रियते इति नास्ति, मया ईषत् अन्यथा उक्तं। त्रिषु एका शक्तिः स्वीक्रियते इति नास्ति, भिन्ना भिन्ना शक्तिरित्येव स्वीक्रियते। भिन्ना भिन्ना शक्तिः स्वीक्रियते इत्येव अत्र अस्ति, गौरवमिति नास्ति। तत्र किमर्थं भिन्ना भिन्ना शक्तिः इति स्वीक्रियते? बलवदनिष्ठ अननुबन्धित्वे एका शक्तिः, कृतिसाध्यत्वे अपरा शक्तिः, इष्टसाधनत्वे च तृतीया शक्तिः इति यदि स्वीक्रियेत तर्हि गौरवं स्यात् किल। तर्हि तत्र एका एव शक्तिर्भवतु इति चेत् तदर्थमुक्तं। तत्रापि विशेषणविशेष्यभावे विनिगमनाविरहात् प्रत्येकं शक्तिः। तत्र एका शक्तिः इति वक्तुं न शक्यते। एका शक्तिः इति कदा स्यात्? एकः यदि पदार्थः स्यात् तर्हि एका शक्तिः इति वक्तुं शक्यते। यथा घटशब्दस्य घटत्वविशिष्टे घटे शक्तिः इति। घटत्वविशिष्टः घटः एकः, तस्मात् एका शक्तिः इति वक्तुं शक्यते। तद्वदत्र नास्ति। बलवदनिष्ठ अननुबन्धित्वं, कृतिसाध्यत्वम्, इष्टसाधनत्वम् इति पदार्थत्रयमस्ति। एतेषां पुनः घटत्वविशिष्टघटः इति वैशिष्ट्यं वक्तुं न शक्यते। अतः पदार्थत्रयमस्ति इति कृत्वा शक्तित्रयम् अवश्यम् अङ्गीकार्यमेव। पदार्थत्रयमस्ति चेत् विशिष्टवैशिष्ट्यं सम्पाद्य एका शक्तिरिति वक्तुं शक्यते किल। यथा घटत्वविशिष्टे घटे एका शक्तिः, तद्वदत्र बलवदनिष्ठ अननुबन्धित्वविशिष्ट, कृतिसाध्यत्वविशिष्ट, इष्टसाधनत्वे शक्तिर्भवतु इति शङ्का स्यात्। विशिष्टे एका शक्तिर्भवतु, एकः पदार्थः भवति किल इति चेत् तत्र उक्तं विशेषणविशेष्यभावे विनिगमनाविरहात्। विशेषणविशेष्यभावे विनिगमनाविरहः अस्ति। किं विशेषणत्वेन ग्राह्यं, किं विशेष्यत्वेन च ग्राह्यम् इत्यत्र नियामकं नास्ति। घटत्वविशिष्टघटः इत्यस्मिन् स्थले तु नियामकमस्ति। घटविशिष्टं घटत्वमिति यदि उच्यते तर्हि गौरवं भवति। घटत्वत्वं तत्र शक्यतावच्छेदकं भवति इति महद्गौरवमस्ति। अतः घटत्वविशिष्टघटः इत्येव तत्र स्वीक्रियते। तत्र विनिगमनाविरहः नास्ति। प्रकृते च विनिगमनाविरहः अस्ति। कथं? विशेषणविशेष्यभावे विनिगमनाविरहः। बलवदनिष्ठ अननुबन्धित्वविशिष्ट, कृतिसाध्यत्वविशिष्ट, इष्टसाधनत्वम् इति ग्राह्यं वा, अथवा बलवदनिष्ठ अननुबन्धित्वविशिष्ट, इष्टसाधनत्वविशिष्ट, कृतिसाध्यत्वमिति ग्राह्यं वा इति विनिगमनाविरहः। इतोपि चतुर्धा वक्तुं शक्यते। आहत्य षोडा भवति। इदानीं मया द्वयमुक्तम्, अन्यथापि वक्तुं शक्यते। इष्टसाधनत्वविशिष्ट, कृतिसाध्यत्वविशिष्ट, बलवदनिष्ठ अननुबन्धित्वम् इति ग्राह्यं वा, अयं तृतीयः। इष्टसाधनत्वविशिष्ट, बलवदनिष्ठ अननुबन्धित्वविशिष्ट, कृतिसाध्यत्वे शक्तिर्ग्राह्या वा इति चतुर्थी कोटिः। कृतिसाध्यत्वविशिष्ट, बलवदनिष्ठ अननुबन्धित्वविशिष्ट, इष्टसाधनत्वे शक्तिरिति वा, कृतिसाध्यत्वविशिष्ट, इष्टसाधनत्वविशिष्ट, बलवदनिष्ठ अननुबन्धित्वम् इत्येवं विशेषणविशेष्यभावः ग्राह्यो वा इत्येवं षोडा विशेषणविशेष्यभावाः अत्र भवन्ति इति कृत्वा विनिगमनाविरहः कथम् अत्र विशेषणविशेष्यभावः ग्राह्यः इत्येवं विनिगमनाविरहः अस्ति। विनिगमनाविरहे सति किं स्यात्? षट्सु अपि अर्थेषु, नाम षट्सु अपि विशेषणविशेष्यभावापन्नेषु शक्तिर्ग्राह्या स्यात्। नाम षट् शक्तयः अङ्गीकृताः स्युः। तदपेक्षया भिन्ना भिन्ना शक्तिरिति स्वीकारे तिस्रः एव शक्तयः कल्पिताः भवन्ति इति कृत्वा विशेषणविशेष्यभावमङ्गीकृत्य शक्तिकल्पनापेक्षया प्रत्येकं शक्तिकल्पनायामेव लाघवमस्ति। अतः प्रत्येकमेव तत्र शक्तिर्भवतु इत्यंशः निरूपितः। नन्वेवं प्रत्येकं शक्तिः इति यदि स्वीक्रियते तर्हि त्रयाणामपि बोधः युगपत् अपेक्षते तन्न स्यात्।
किमर्थं युगपत्त्रयाणां बोधः अपेक्षते इति चेत् अन्यतमं किञ्चित् नास्ति चेत् प्रवृत्तिर्न भवति इति पूर्वं निरूपितम्। अतः त्रयाणामपि बोधः अपेक्षते। युष्माभिस्तु प्रत्येकं शक्तिः स्वीकृता, तर्हि त्रयाणां युगपद्बोधः कथं वक्तुं शक्यते? कश्रमः इति चेत् अन्यत्र पश्यामः, हरिशब्दस्य अनेकेष्वर्थेषु भिन्ना भिन्ना शक्तिरस्ति। यथा हरिशब्दस्य विष्णुरप्यर्थः सिंहः इत्यप्यर्थः अस्ति, अश्वः इत्यप्यर्थः अस्ति, मर्कटः इत्यप्यर्थः अस्ति। तर्हि एवं हरिशब्दस्य अनेके अर्थाः वर्तन्ते। अनेकेष्वर्थेषु भिन्ना भिन्ना शक्तिरस्ति। विष्णौ या शक्तिः तदपेक्षया सिंहे अन्या शक्तिः, तदपेक्षया अश्वे अन्या एव शक्तिर्वर्तते। इत्येवं भिन्ना भिन्ना एव शक्तिरस्ति, प्रत्येकं शक्तिरस्ति। इदानीं हरिः पूज्यः इति यदि वाक्यं प्रयुज्यते, तत्र हरिशब्दस्य प्रयोगः कृतश्चेत् एकेन हरिशब्देन विष्णुः, सिंहः इत्येतेषां सर्वेषां बोधः भवति इति नास्ति। हरिः तत्र पूज्य इति शब्दवशात् विष्णोरेव इत्येवं स्यात्, परन्तु अन्यत्र हरिः अस्ति इत्येवं यदि स्वीक्रियते, तत्र चतुर्णामपि बोधः भवति इति नास्ति। एकस्य कस्यचित् बोधो भवति। शब्दः अस्ति चेत् एकस्य कस्यचित् बोधो भवति। चतुर्णामपि अनेकेषां शक्तिरस्ति इति कृत्वा सर्वेषां बोधः भवति इति नास्ति। तर्हि नानार्थकस्थले अनेकेषु अर्थेषु भिन्ना भिन्ना शक्तिरस्ति इति यत्र दृष्टं, तत्र सकृत् शब्दः प्रयुक्तश्चेत् एकः कश्चन अर्थः उपस्थितो भवति, अनेकेषाम् अन्येषाम् अर्थानां तत्र उपस्थितिर्न भवति। एकस्यैव कस्यचित् अर्थस्य उपस्थितिर्भवति। तद्वत् अत्रापि यदि प्रत्येकं शक्तिः स्वीक्रियेत, एकस्यैव कस्यचित् अर्थस्य उपस्थितिः स्यात्, त्रयाणाम् उपस्थितिर्न स्यात्। अस्माकं तत् त्रयाणाम् उपस्थितिरपेक्षते इति पूर्वं निरूपितम् अन्यतमाभावे प्रवृत्त्यदर्शनादित्यनेन। तर्हि त्रयाणां बोधः कथं तत्र वक्तुं शक्यते इति शङ्का स्यात्। तदर्थमुक्तं पुष्पवन्तशब्दवच्च व्युत्पत्तिवैचित्र्यात् युगपदर्थत्रयस्यापि बोधः इति। तत्र पुष्पवन्तशब्दं दृष्टान्तीकृत्य भिन्ना भिन्ना शक्तिरस्ति, प्रत्येकं शक्तिरस्ति चेदपि एकस्मादेव शब्दप्रयोगात् त्रयाणामपि बोधः सम्पादयितुं शक्यते इत्यंशः निरूपितः। तत्र दृष्टान्तः अस्ति पुष्पवन्तशब्दः इति। पुष्पवन्तशब्दस्य सूर्यः चन्द्रमाः इत्यर्थद्वयमस्ति। सूर्यचन्द्रमसोः बोधः पुष्पवन्तशब्देन भवति। तत्र सूर्ये चन्द्रमसि च शक्तिर्वर्तते इति अर्थद्वयं पुष्पवन्तशब्दस्य अर्थद्वयमस्ति। द्वयोरप्यर्थयोः नियमेन बोधो भवति पुष्पवन्तशब्देन। तत्र कदाचित् सूर्यस्य बोधः, कदाचित् चन्द्रमसः बोधः इति नास्ति। सकृत् पुष्पवन्तशब्दः यदि प्रयुक्तश्चेत् तत्र उभयोरपि बोधो भवति इति। तद्वत् तत्रापि व्युत्पत्तिवैचित्र्यं स्वीकृत्य कार्यकारणभावे शक्तिग्रहसम्बन्धिकार्यकारणभावे पदार्थोपस्थिति उपयोगि कार्यकारणभावे वैचित्र्यं सम्पाद्य, नाम अत्र वैलक्षण्यं किञ्चिदस्ति। हरिशब्दापेक्षया वैलक्षण्यम् अत्र सम्पाद्य तादृशकार्यकारणभावे तथा कार्यकारणभावं परिष्कृत्य युगपदर्थत्रयस्यापि बोधः, अर्थत्रयस्य बलवदनिष्ठ अनुबन्धित्व कृतिसाध्यत्व इष्टसाधनत्वरूप अर्थत्रयस्य युगपद्बोधो भवति इति स्वीकर्तुं शक्यते। अतः अनुपपत्तिर्नास्ति, हरिशब्दवत् नास्ति। यद्यपि हरिशब्दवत् प्रत्येकम् अर्थेषु शक्तिरस्ति, तथापि पुष्पवन्तशब्दस्थले यथा अनेकेषाम् अर्थानां युगपद्बोधो भवति, तद्वदत्रापि लिङ् पदेन त्रयाणामप्यर्थानां युगपद्बोधः सम्पादयितुं शक्यते, अनुपपत्तिर्नास्ति। अतः लिङ् शब्दस्य त्रिषु शक्तिर्भवतु। तादृशत्रयाणां बोधः पदार्थोपस्थितिः लिङ् पदज्ञानेन भवति। तदुत्तरकाले चिकीर्षा भवति, तदुत्तरकाले प्रवृत्तिः वक्तुं शक्यते। इत्येवं रीत्या प्रवृत्तौ लिङ्गादिज्ञानस्य उपयोगः परम्परया उक्तः भवति। एतन्निरूपणकाले लिङ्गादिशब्दस्य इष्टसाधनत्वादिकम् अर्थः इत्यंशः उक्तः। तर्हि पूर्वं या शङ्का कृता करणत्वबोधकशब्दाभावादिति, अत्र
लिङ् शब्दस्य इष्टसाधनत्वमर्थः। यजेत इत्यत्र लिङ् शब्दः अस्ति। लिङ् शब्दस्य इष्टसाधनत्वमर्थः। तच्च इष्टसाधनत्वं यागे अन्वेति, धात्वर्थे अन्वेति। तर्हि कथं बोधः जातः? यागः इष्टसाधनत्वविशिष्टः इत्येवं बोधो जातः। तर्हि साधनत्वबोधः वेदेन जातः एव अस्ति। विधिर्नाम कः इत्यपि अस्माभिरिदानीं निरूपितम् इत्येतत् त्रितयमेव विधिः इत्युच्यते। तर्हि तादृशविधिबोधित इष्टसाधनत्वं यागे ज्ञातमेव अस्ति। यतोहि लिङ् शब्देन इष्टसाधनत्वं बुध्यते, त्रितयं बुध्यते, तत्र इष्टसाधनत्वमपि बुध्यते। इष्टसाधनत्वं यागे अन्वेति, तर्हि इष्टसाधनीभूतः यागः इति वेदेन बोधः भवति। अतः वेदबोधित यागगतश्रेयसाधनत्वं कथं वेदेन बोध्यते इत्यंशः नैयायिकरीत्या अत्र प्रतिपादयितुं शक्यते। यतोहि तत्र इष्टसाधनत्वं लिङ्पदेन बुध्यते, स च धात्वर्थे, तच्च धात्वर्थे अन्वेति। अतः वेदबोधितश्रेयसाधनत्वं यागस्य वक्तुं शक्यते, यागस्य धर्मत्वम् उपपादयितुं शक्यते। तृतीया विभक्तिर्नास्ति चेदपि लिङ्पदानुरोधेन धर्मत्वम् इष्टसाधनत्वं वक्तुं शक्यते इति धर्मत्वं सुस्थम् इति नैयायिकानाम् अत्र मतं निरूपितं। तस्य व्याख्यानमग्रे अस्ति, तद् अग्रिमकक्षायां पश्यामः। नमस्कारः।